नमः। लोचल निवासाय नित्याय परमात्मने बलभद्रसुभद्राभ्यां जगन्नाथाय ते नमः। मन्यः सुर सरस्वती खंडागारस्य रक्षणे पोषणे च तत्परः विद्वांसः भगवद्विधानां विदुषाम् आशीर्वादात् अस्माकं महर्षि व्यासदेव राष्ट्रीय प्राच्यविद्या गवेषणा केंद्र पक्षतः इयं व्याख्यानमाला प्रचलति। तत्र पर्यायक्रमे वैदिक शास्त्रस्य दर्शन शास्त्रस्य पर्यालोचना अनन्तरं व्याकरण शास्त्रस्य पर्यालोचना भवति। महामहिम शालिनां पूर्वकुलपतिनां आचार्य हरे कृष्ण सत्पति महोदयानां साक्षात् आशीर्वादेन भगवतः नीलाचलनाथस्य जगन्नाथस्य च आशीर्वचसा करुणया अयं कार्यक्रमः प्रचलति। तत्र अद्य ये विद्वांसः अस्माभिः सह संयुक्ताः सन्ति आचार्यः राकेश दास महोदयः शब्दप्रतिष्ठित विश्वविद्यालये रामकृष्ण मिशन विवेकानंद गवेषणा शैक्षिक गवेषणा संस्थाने विश्वविद्यालये कार्यरताः सन्ति। विवेकानन्दस्य वाणी यथा सम्पूर्णे विश्वे किमपि उद्वेलनं चकार तथैव राकेश दास महोदयानामेव भाषणमध्ये अस्माकं व्याख्यानमालायां किमपि उद्वेलनं करिष्यति। विषयस्तु नवीनः तत्त्वमपि नवीनं तत्तु अस्माकं पुरस्तात् उपस्थापयितुं गच्छन्ति राकेश दास महोदयाः सौभाग्यात् समागताः सन्ति। अस्माकं रायगंज विश्वविद्यालयस्य प्रमुखाः शाब्दिकाः प्रशान्तकुमार महला महोदयः स्वागतिकरूपेण संयोजकरूपेण अस्माभिः सह संयुक्ताः सन्ति। युग वैयाकरणाः आचार्य प्रियव्रत मिश्र महोदयाः नान्दीवाक्यार्थमपि संयुक्ताः सन्ति। तिरुपतीयाः श्रीयुक्त डॉक्टर दुर्गाशरणरथ महोदय। अहं पश्यामि अद्य तु प्रायशः सङ्गणकयन्त्रस्य कः प्रभावः इति श्रोतुं भारतस्य लब्धप्रतिष्ठाः बहवः विद्वांसः अत्र सन्ति। अस्माकं गवेषणा केन्द्रस्य निर्देशक महोदय उमाकांत पंडावर्या सन्ति, गगनचंद्र देव महोदय सन्ति, परिणीता महोदय सन्ति, कुलदीप महोदयः एव दिल्लीतः सन्ति। अनुरुन्धे प्रियव्रत महोदयः एव कार्यक्रमं परिचालयन्तु। अहं तु मार्गे अस्मि, एतदर्थ पदाति नेत्रासमस्यापि भविष्यति। किशोरपाणि महोदय अचिरात् एव जयन् करिष्यन्ति। तेऽपि अद्य अस्माभिः संयुक्ताः सन्ति। अस्माकं सौभाग्यं राकेश दास महोदयानां मुखारविन्दात् कामपि मधुरां वाणीं श्रुत्वा व्यासश्री परिवारस्य कार्यक्रमं सार्थकी कुर्मः इति चालने विरामं अस्तु। प्रियव्रत कार्यक्रमं चालयति। नः कोऽपि कारुण्यराशिः नमस्ते नमो नमः। महतः हर्षप्रकर्षस्यायम् अवसरः यद्व्यासश्री व्याख्यानमालेयं येयं व्याख्यानमाला प्रायशः वर्षद्वयात् प्राक् सार्धैकवर्षात् प्राक् आरब्धा। सेयं व्याख्यानमाला इदानीम् एकसप्ततितम पुष्पे सम्प्रति वरीवर्ति। वाङ्मयं दर्शन वाङ्मयं च आश्रित्य 50 व्याख्यानानि, ततः परं व्याकरण शृङ्खलाम् आश्रित्य एतावता 20 व्याख्यानानि सम्पन्नानि। अद्य व्याकरण शृङ्खलायाः 21तमं व्याख्यानमिदं किमपि नूतनं स्यात्। शास्त्रीय विषयाः प्रायशः इदानीं कर्णगोचरीभूताः समभूवन्। सम्प्रति व्याकरण शास्त्रस्य कथम् अर्वाचीने युगे तस्य प्रासंगिकता वर्तते इति परिचाययितुम् अद्य कश्चन नवीन एव विषयः अस्माभिः उपन्यस्तः। सम्पूर्णस्य संकल्पनस्य ये आधारभूताः अस्माकं मार्गदर्शकाः, अस्माकं पितृतुल्याः आचार्याः, स्वनामधन्याः सर्वशास्त्रेषु कृतश्रमाः आचार्याः वाग्मिनः प्रोफेसर हरेकृष्ण शतपथिवर्याः अस्माकं मार्गदर्शकत्वेन प्रति रविवासरम् उपस्थाय अस्मान् दिशं निर्दिशन्ति। अतः प्रसंगेऽस्मिन् आदौ तेषां चरणनलिनयोः प्रणतिततिः विनिवेद्य अद्य अस्मान् उद्बोधयितुं समागताः सन्ति युव विद्वांसः। शास्त्रे अर्वाचीने संगणके च
तलस्पर्शिणः विद्वांसः अमी आचार्याः तादृशाः विरला एव भवन्ति येषां शास्त्रे गतिः भवति तेषाम् आधुनिकेऽपि गतिः स्यात् येषां च आधुनिके गतिः तेषां शास्त्रे गतिः स्यात् इति तादृश सन्ति ते तादृशेषु विरलेषु अमी अपि आचार्याः विरलेषु अपि विरलाः आचार्याः राकेशदासवर्याः अस्माकं सौभाग्यात् अस्माकं प्रार्थनाम् उरलीकृत्य समागताः सन्ति इति तान् च प्रसङ्गेऽस्मिन् प्रणिपत्य स्वागतिकत्वेन उपस्थिताः सन्ति अस्मदग्रजकल्पाः प्रथितशाब्दिकाः प्रशान्तकुमार महलावर्याः तान् च प्रसङ्गेऽस्मिन् प्रणिपत्य अन्ये वरिष्ठाः विद्वांसः अत्र समागताः सन्ति प्रतिरविवासरं समागत्य अत्र अस्मान् प्रेरयन्ति इति समेभ्योऽपि वरिष्ठेभ्यः आचार्येभ्यः प्रसङ्गेऽस्मिन् प्रणतिततिः विनिवेद्य शुश्रूषवः ये सन्ति अत्र छात्राः आचार्यकल्पाः तेऽपि तान् सर्वान् च प्रसङ्गेऽस्मिन् स्वागतं व्याहृत्य अहं सम्प्रति माङ्गलिकान् आचार्यान् दुर्गाशरण रथवर्यान् अनुरुन्धे यत् वैदिकमङ्गलेन सभामिमाम् आरभन्तामिति। रथवर्याः। श्रीगुरुभ्यो नमः। हरिः ओम्। पस्ते अस्त्वरचिषे अन्याग्स्ते अस्मत्तौ बन्धुहेतयः पावको अस्मभ्यग्नो शिवो वा नृषदेवेळत्सुषदेवेड्वर्हिषदेवेड्वानसदेवेट् स्वर्विदेवेट् ये देवा देवानां यज्ञियानाग्नो संवत्सरीणमुप भागमासोते ये देवा देवेषु वधीदेवत्वमायन्ये ब्रह्मणः पुर एतारो अस्य येभ्यो न ऋते पवते धाम किञ्चन न ते दिवो न पृथिव्या अधस्निषु। हरिः ओम्। माङ्गलिकानाम् आचार्याणामपि मङ्गलं वो भवितु इति वयम् अत्र प्रार्थयामहे। समेषां विशिष्य सभापतीनाम् आचार्याणां शतपतिवर्याणां वक्तॄणाम् आचार्याणां राकेशदासवर्याणाम् इतरेषां च महतां विदुषां समेषामपि स्वागतार्थम् अत्र स्वागतिकत्वेन उपस्थिताः सन्ति रायगंज विश्वविद्यालयस्य आचार्याः प्रशान्तकुमार महलावर्या। तान् अहम् अनुरुन्धे यत् स्वागतवचनेन सर्वान् अस्मान् आप्लावयन्तु इति। ओम नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजिते शतज्ञानदीप व्याख्यानमालायाः अद्य भवति 61तमं व्याख्यानं। व्याकरण श्रृंखलायाः अद्य भवति 21तमं व्याख्यानम्। अत्र चर्चासत्रस्य सभापति महोदयाः किस् विश्वविद्यालयस्य अपि च तिरुपतौ अवस्थितस्य राष्ट्रीय संस्कृत विद्यापीठस्य कुलपतिचराः, इदानीं भुवनेश्वरे अवस्थितस्य किट् विश्वविद्यालयस्य अध्यात्म धर्म विद्या अध्ययन केन्द्रस्य अध्यक्ष महोदयाः, अस्माकं समेषाम् आचार्याः गुरुवर्याः हरेकृष्ण सत्पथी महोदयाः एते भारतमातुः वरपुत्रेषु अन्यतमाः सन्ति। येषां मार्गनिर्देशेन अयं कार्यक्रमः प्रचलति। तेषां गुरुवर्याणां चरणकमलयोः प्रणमाञ्जलिं व्याहरामि। व्यासश्री परिवार पक्षतः तेषां स्वागतं करोमि। अत्र चर्चासत्रस्य ये भवन्ति अद्य आधारपुरुषाः ते कोलकाता नगर्यां बेलूर इति स्थाने अवस्थितस्य रामकृष्ण मिशन शैक्षणिक शोध संस्थानस्य संस्कृत विभागस्य सहायक आचार्याः डॉक्टर राकेश दास महोदयाः। व्याकरण शास्त्रे संगणक शास्त्रे च इमे महान्तः विद्वांसः भवन्ति। पारंपरिक व्याकरण शास्त्रे इमे दक्षाः सन्ति।
यद्यपि इमे अवस्थितस्य राष्ट्रीय संस्कृत विद्यापीठतः शास्त्रीय परंपरायां व्याकरणम् इमे अधीतवन्तः। संगणक शास्त्रे एतेषां महती रुचि वर्तते। एतेषां विद्यावारिधिः अपि संस्कृत व्याकरणं संगणक विज्ञानं च आधारीकृत्य एव। महान्तः वैयाकरणाः प्रसिद्धाः विद्वांसः संगणक शास्त्रवेत्तारः के रामकृष्ण आचार्यलु एतेषां मार्गदर्शकाः सन्ति। अतः व्याकरण शास्त्रस्य अपि च संगणक शास्त्रस्य संगणक विज्ञानस्य महान् समन्वयः एतेषु महोदयेषु परिदृश्यते। एतेषां प्राथमिकी शिक्षा बेलूर मठादेव संपन्ना अभवत्। अतः पारंपरिक शिक्षायाः आधुनिक शिक्षायाश्च समन्वयः दृश्यते महोदयानां समीपे। अस्माकं संचालक महोदयानां प्रियव्रत महोदयानां सहपाठिनः एते भवन्ति। एतेषां बहवः प्रबन्धाः राष्ट्रीय अन्ताराष्ट्रीय पत्रिकायां प्रकाशिताः सन्ति। महदिदं सौभाग्यम् एतादृशाः विद्वांसः अस्माभिः सह संयुक्ताः सन्ति। अतः तेभ्यः महोदयेभ्यः व्यासश्री परिवार पक्षतः अहं स्वागतं व्याहरामि। अद्य एतेषाम् आलोच्य विषयो वर्तते व्याकरण शास्त्रं संगणक विज्ञानं च। स्वागतं करोमि अहम् अस्माकं समीक्षक महोदयान् आचार्यान् किशोरचन्द्र पाढी वर्यान्। प्रति रविवासरम् अत्र उपस्थाय ते सम्यक् रूपेण समीक्षां कुर्वन्ति। तान् महोदयान् व्यासश्री परिवार पक्षतः अहं स्वागतं व्याहरामि। कार्यक्रमस्य आयोजकाः आशु कवयः प्रसिद्धाः आलङ्कारिकाः आचार्याः बुद्धेश्वर षडङ्गी महोदयाः जे सदैव छात्राणाम् उपकारार्थं कार्यं कुर्वन्ति। व्यासश्री परिवार पक्षतः तान् अपि स्वागतं करोमि। स्वागतं व्याहरामि अस्माकं संचालक महोदयानां कृते जे भवन्ति प्रसिद्धाः वैयाकरणाः प्रसिद्धाः कवयः समेषां प्रियाः डॉक्टर प्रियव्रत महोदयाः। व्यासश्री परिवार पक्षतः तेभ्यो महोदयेभ्यो अत्र अहं साधुवादं कृतज्ञतां स्वागतं व्याहरामि। अत्र जे गवेषकाः जे सर्वे अंशग्रहीतारः जे बहवः विद्वांसः अत्र अस्माभिः सह संयुक्ताः सन्ति तेभ्यो सर्वेभ्यो अहम् अत्र साधुवादं कृतज्ञतां स्वागतं व्याहरामि। सर्वे आगच्छन्तु वयम् अद्य शृणुम व्याकरणशास्त्रं संगणक विज्ञानं च। अतः इदानीम् अहं प्रियव्रत महोदयम् अनुरुन्धे अग्रे प्रसारयितुं कार्यक्रमं। प्रियव्रत। स्वागतिकेभ्यः आचार्येभ्यः प्रोफेसर प्रशांत कुमार महलावर्येभ्योऽपि वयम् अत्र प्रसंगे स्वागतं व्याहरामः। सम्प्रति अस्य सम्पूर्णस्य संकल्पनस्य ये आधारभूताः ये बीजभूताः यान् परितः वयं सम्भ्रम्यमाणाः एतादृश सारस्वत कर्मणि संलग्नाः भवेम तत्तादृशाः आचार्याः सर्वतंत्र स्वतंत्राः आचार्याः किं प्राचीन शास्त्रं किं वा अर्वाचीन शास्त्रं सर्वशास्त्रेषु दक्षाः अमे आचार्याः अस्माकं सभाध्यक्षाः समेषामपि प्रेष्ठाः आचार्याः प्रोफेसर हरेकृष्ण सुतपतिवर्या तान् अहम् अनुरुन्धे यत् अध्यक्षीय भाषण पुरस्सरम् अस्मान् अनुगृह्णन्तु इति। आचार्याः। धन्यवादाः। सर्वेभ्यः नमो नमः। अद्य अस्माकं परमं सौभाग्यं यत् व्याकरणशास्त्रस्य एकां तत्र दिग्बलयम् अस्माकम् इदं चर्चासत्रं प्रचलति। अस्माकं परम्परायां विद्यते काणादं पाणिनीयं च सर्वशास्त्रोपकारकम्। विशेषतः व्याकरणशास्त्रस्य सम्पर्कः सर्वेषु शास्त्रेषु सर्वैः शास्त्रैः सह एव विद्यते।
अलङ्कारशास्त्रं भवतु, दर्शनशास्त्रं भवतु, भाषाविज्ञानशास्त्रं भवतु वा आधुनिकविज्ञानशास्त्रं भवतु, सर्वेषां शास्त्राणां सम्पर्कः व्याकरणेन सार्थः। कुतः पाणिनिः भवति सर्वश्रेष्ठः वैज्ञानिकः। वैयाकरणः न केवलं भाषाविज्ञानवित्, सर्वश्रेष्ठ वैज्ञानिकः। अष्टाध्याय्याः प्रणयनं तेन एवं प्रकारेण कृतं येन समग्र संस्कृत वाङ्मयः एव नियमितः। तत् व्याकरणं बहुवरेव आसीत्, सम्प्रत्यपि प्रचलति, आगामिनि काले अपि प्रचलिष्यति। कुतः व्याकरणस्य एतादृशी प्रासंगिकता, विज्ञानसम्मतता विद्यते, जाम् आधारीकृत्य व्याकरणस्य मध्ये किमपि दुर्बलतां कामपि दुर्बलतां प्रदर्शयितुं न कोऽपि समर्थः भवति। ये आधुनिक भाषा विज्ञान विशारदाः विद्यन्ते ते अपि पाणिनेः व्याकरणमेव अनुसरन्ति। अद्य अस्माकं सौभाग्यं पाणिनेः व्याकरणं कथं संगणकशास्त्रेण सार्धं सम्पृक्तं प्रकरणं भवतु वा प्रकरणान्तराणि भवन्तु, आधारीकृत्य कथं शास्त्रस्य उपयोगितां वयं प्रदर्शयितुं प्रतिपादयितुं समर्थाः भवामः। शास्त्रस्य प्रतिपुरुषं प्रति जनरेशन् नूतनतया निर्माणं भवति। कथयन्ति इयं या भाषा संस्कृत भाषा पाणिनि विज्ञान सम्मता, पाणिनि व्याकरण सम्मता जा संस्कृत भाषा, सर्वासु भाषासु सा भाषा एव प्रमुखा भाषा भवति संगणके तस्या भाषायाः प्रयोगार्थम्। अस्माकं तिरुपति विश्वविद्यालये एतस्मिन् प्रसंगे बहु अनुसन्धानं कृतं, क्रियते च। सौभाग्यम् अस्माकं जे राकेश दास महोदयाः अद्य आधारपुरुषरूपेण अत्र विराजन्ते। ते अस्माकं विश्वविद्यालयस्य सुनामधन्याः एव विद्यार्थिनः भवन्ति, गवेषकाः भवन्ति। रामकृष्णाचार्य महोदयाः एतस्मिन् ते महान्तः वैयाकरणः, तैः एतस्मिन् प्रसंगे अपि महत्वपूर्णं कार्यं कृतम्। एतस्मिन् प्रसंगे भारतवर्षे यत् कार्यं न कृतं ततोऽधिकतया कार्यमेव तत्र अमेरिकादिषु देशेषु एव कृतम्। सर्वप्रथमः लेखः यत् पाणिनि व्याकरणेन सार्धं संगणकयन्त्रस्य महान् सम्पर्कः अस्ति, प्रबन्धः सर्वप्रथमः शोधप्रबन्धः अहं चिन्तयामि अमेरिकायामेव प्रसिद्धपत्रिकायां प्रकाशितः आसीत्। तदनन्तरं काक महोदयैः बहुवारम् एतस्मिन् प्रसंगे विभिन्नेषु पत्रेषु एव कारकप्रकरणस्य वैशिष्ट्यम् आधारीकृत्य संगणकयन्त्रे कथं संस्कृतभाषायाः प्रयोगं कर्तुं वयं समर्थाः तद्विषये बहवः शोधप्रबन्धाः तैः प्रतिपादिताः। तदनन्तरम् अस्माकं हैदराबाद विश्वविद्यालये अस्माकं NLP सेंटर लैंग्वेज प्रोसेसिंग विषये दत्तौ एव अम्बाकुलकर्णी महोदयः तत्रैव आसीत्। एतेषां सर्वेषां सहयोगेन अयं विषयः JNU मध्ये अपि अस्माकं प्रोफेसर आचार्याः विद्यन्ते, अन्यत्रापि सन्ति। प्रदेशे केशवचंद्र दास महोदयाः तैः अपि आर्टिफिशियल इंटेलिजेंस एंड संस्कृत इति विषये एकं पुस्तकम् अपि रचितं। तदनन्तरं रूर्की विश्वविद्यालये अहं चिन्तयामि 1987 मध्ये रूर्की IIT रूर्की मध्ये एकं गवेषणात्मकम् आलोचनाचक्रमेव अनुष्ठितं, तत्रापि अहं योगदानं कृतवान्। अतः बहवः वैज्ञानिकाः IT तत्त्वविशारदाः ते अपि प्रसंगेऽस्मिन् कार्यं कुर्वाणाः सन्ति। अपि अस्माभिः क्रमशः प्राप्यते। एकः समयः आगमिष्यति यस्मिन् समये तत्र
कंप्यूटर यंत्रस्य पूर्तिः नैव भवति त्यापि भवन्ति मूर्खा जस्तु क्रियावान् पुरुषस्य विद्वान्। अतः यदा कंप्यूटर यंत्रेण सार्धं संपर्कः इति विषयम् आधारीकृत्य वयं किमपि आलोचनां कुर्मः तदा शास्त्राणां क्रियात्मक दिशा एव तत्र प्रतिपादिता भवति। जस्तु क्रियावान् वयं सर्वे क्रियावन् भवामः। शास्त्राणाम् उपयोगिता अस्माकं जीवने भवतु जीविकायां भवतु अस्माकं सर्वत्र एव दैनन्दिन व्यवहारे भवतु इति सर्वेषां लक्ष्यं। तदर्थं शास्त्राणां सृष्टिः भवति। शास्त्रमेव अस्माकं कृते विशिष्टं प्रमाणं जे शास्त्र प्रमाणं विहाय प्रददति तत् प्रमाणं गौणमेव भवति। अतः वेदः सर्वेषु प्रमाणेषु सर्वोत्कृष्टं प्रमाणं समानानां प्रमाणं परमं श्रुतिः इति। वेद वेद व्याकरण संगणक यन्त्रम् एतेषां सर्वेषां पारस्परिकः यः समन्वयः विद्यते सः समन्वयः वैज्ञानिकानां कृते भाषातत्त्वविदां कृते संस्कृतज्ञानां कृते सर्वेषाम् अनुसन्धातॄणां कृते एकः उत्साहजनकः विषयः भवति। नूतन शिक्षानीतौ इंटरडिसिप्लिनरी मल्टीडिसिप्लिनरी ट्रांसडिसिप्लिनरी विषयेषु अनुसंधानं कर्तव्यम् इति भारत सर्वकारेण प्रतिपादितम्। तदर्थं विश्वकर्मरताः सन्ति। अस्माकं राकेश दास महोदयाः तस्यां दिशि एव कार्यं कुर्वाणाः सन्ति। अतः ते धन्यवादार्हाः। अद्य ते उपस्थिताः सन्ति कनिष्ठाः वरिष्ठाः किशोर चंद्र पाढ़ी महोदयाः राधा माधव दास महोदयाः जे महान्तः वैयाकरणाः अलेख चंद्र षडंगी महोदयाः अस्माकं सर्वे एव पंकज व्यास महोदयाः सर्वे महान्तः वैयाकरणाः। अस्मिन् प्रसंगे तैः बहुकार्यमेव कृतम्। रामकृष्णमाचार्य महोदयाः एते सर्वे एव अस्माकं सर्वे सुहृदाः एव भवन्ति। तैः गिरीशाचार्य महोदयाः जेएनयू मध्ये विद्यन्ते। सर्वैः केशवचंद्र दास महोदयाः सर्वैः बहुकार्यं क्रियते क्रियमाणं दृश्यते। एतदर्थं सर्वेभ्यः ते सर्वे अस्माकम् उत्साहप्रदातारः भवन्ति। अस्माकं पृष्ठपोषकाः भवन्ति मार्गदर्शकाः भवन्ति। भारत सर्वकार पक्षतः यत् बादरायण सम्मानं प्रदीयते तत्र एकं मुख्यं कारणं भवति जे केवलं युवानः विद्वांसः संस्कृत विषये कार्यं कुर्वन्ति तेभ्यः विज्ञानस्य प्रयुक्तिविद्यायाः विशेषतः कंप्यूटर यन्त्रस्य संगणक यन्त्रस्य प्रसंगे जे गवेषणां कुर्वन्ति जे कार्यं कुर्वन्ति तेषां कृते सर्वोच्च राष्ट्रपति सम्माननं प्रदीयते बादरायण सम्मानरूपेण। अतः सर्वेषां प्रोत्साहनार्थं बहुविधा व्यवस्था अस्माभिः कृता एव। कथं संगणक यन्त्रस्य व्याकरणेन सार्धं संस्कृतशास्त्रेण सार्धं विद्यते तत् प्रतिपादयितुं तेन संस्कृतस्य महत्त्ववृद्धेर् न केवलं भारतवर्षे समग्र विश्वे एव भविष्यति। अतः आगच्छन्तु सर्वे वयं सर्वे श्वस्यामः। राकेश दास महोदयानां कृते पुनरेकवारम् अभिनन्दनं जे अस्माकं सर्वे अत्र संयुक्ताः सन्ति तेभ्यः सर्वेभ्यः अभिवादनं विनिवेद्य विरमामि विस्तरात्। धन्यवादाः नमस्काराः। नितान्तं कृतकृत्याः वयम् आचार्याणाम् आशीर्वादेन सर्वदा अत्र समागत्य समुचित दिशं च निर्दिश्य अस्मान् सत्पथम् आरोहणाय सर्वदा प्रेरयन्ति इति तत्तादृशाः आचार्याः अत्र समागत्य कथंकारं संस्कृत शास्त्राणां संगणकेन सह समन्वयः अस्ति अग्रे भविष्यति तद्दिशि कार्यं करणीयम् इति प्रेरणाः दत्तवन्तः। तत्तादृशेभ्यः आचार्येभ्यो वयम् अत्र प्रसंगे प्रणति पुरस्सरं कार्तज्ञं व्याहरामः।
सम्प्रति सोऽयं कालः आचार्य प्रियव्रत एतस्मिन् प्रसंगे श्रीनिवास बर्खेडी महोदयाः तेऽपि कविकुलगुरु संस्कृत विश्वविद्यालये कुलपतयः सन्ति। तेऽपि बहु कार्यं कुर्वन्ति। अस्माकं प्रियव्रतः अपि बहु कार्यं करोति। बहुषु विश्वविद्यालयेषु एतस्मिन् प्रसंगे कार्यं भवति। कथनस्य एतदेव आभिमुख्यं यत् अयं विषयः सम्प्रति इमर्जिंग विषयः भवति। सर्वे आकृष्टाः भवन्तु इमं विषयं प्रति। तेन अस्माकं संस्कृतस्य गौरवं समग्र विश्व दरबारे पुनः प्रतिष्ठापितं भविष्यति। धन्यवादाः। नितान्तं प्रेरणादायिनीयं वार्ता आचार्याणां। सम्प्रति अस्यैव कालः, सम्प्रति सङ्गणकस्यैव कालः, अतः संस्कृतेन सह कथं सङ्गणकस्य समन्वयः स्यात् तद्दिशि अस्माकं कार्यं भवेत् इति आचार्यः आशीर्वादपुरस्सरम् अस्मान् अवादिषुः। अतः तेभ्यः पुनः प्रणामाञ्जलिं विनिवेद्य सम्प्रति समीक्षकत्वेन समागताः सन्ति अत्र किशोरचन्द्र पाढीवर्याः। ताञ्च अत्र स्वागतं व्याहृत्य सम्प्रति मुख्यवक्तृत्वेन समागताः सन्ति प्रथिताः आचार्याः युवविद्वांसः, प्राच्य अर्वाचीन उभय विद्या विशारदाः अमी आचार्याः। अहं नैकटिकोऽस्मि तेषां, यतोहि निकटे एव उषित्वा अध्ययनं कृतवान्। तादृशाः आचार्याः यथा पारम्परिकशास्त्रे अमीषां गतिः तथैव अर्वाचीन विद्यायामपि अमीषां गतिः विद्यते। यथा मया उक्तं तादृशाः विरला एव भवन्ति यत्र मणिकाञ्चन संयोगः भवति। तादृशाः अमी आचार्याः राकेश दास वर्याः अद्य अस्माकं प्रार्थनाम् उररीकृत्य समागताः सन्ति। यथा उक्तं संगणकाय या कोडिंग भाषा कूटभाषा उपयुज्यते तदर्थं संस्कृत भाषा उपयोगिनी भवति, यतोहि अस्याः भाषायाः व्याकरणं परिशुद्धं भवति इति बहुधा प्रमाणितं वैज्ञानिकैः। अतः तद्दिशि इदानीं कार्यं प्रचलति। तद्दिशि अमी आचार्याः अपि कार्यं कुर्वन्ति इति अस्मिन् प्रसंगे एते एव अत्र उपयुक्ताः भवन्ति वक्तुम् इति मनसि निधाय अमी आचार्याः अस्माभिः प्रार्थिताः। सादरञ्च अस्माकं प्रार्थनाम् उररीकृत्य ते समागताः सन्ति इति तान् अनुरुन्धे अहं यत् प्रसंग अस्मान् विषयेऽस्मिन् उद्बोध्य अस्मान् अनुगृह्णन्तु इति। सा मे वाग्देवता निवसतु वदने सर्वदा सुप्रसन्ना। नमः सभायै। अस्याः सभायाः किरीटभूषणत्वेन समुपस्थिताः आचार्याः हरे कृष्ण शतपथी महोदयाः, तेषां वैदुष्य विषये शास्त्रादि मनीषा विषये अत्र वक्तव्यं नास्ति। एकः विशिष्टः गुणः पूर्ववर्तिभिः वक्तृभिः अनुल्लिखितः मया उल्लिख्यते, एतेषां वात्सल्यं छात्रेषु। यतः एतेषाम् अधीने एव अस्माभिः अध्ययनं कृतं तिरुपतौ यदा अहं छात्रः। तस्मिन् काले अहम् अपि च प्रियव्रतः अपि अस्माकं सतीर्थः एव। तेषां वात्सल्यं तस्मिन् काले अस्माभिः वात्सल्यपीयूषमेव प्राप्तं। तेषामेव वस्तुतः वात्सल्यम् अपि च तेषां महती प्रेरणा एव आसीत्। अस्मिन् विषये मया यद् अध्ययनादिकं कृतं तेषां विशिष्टं तत्र प्रेरणम् आसीत्। अपि च अस्माकम् आचार्यचरणाः प्रोफेसर् के.वी. रामकृष्णमाचार्युलु महोदयाः, तेषामपि विशिष्टमेव तत्र प्रेरणमासीत्। अपि च इदानीं मया अत्र यद् उच्यते विषयोपस्थापनं क्रियते तत्
कदाचित् विषयोपस्थापनत्वेन सभाया पुरस्ताद् उच्यते, किन्तु मम कृते परीक्षारूपिणी इयम् उपस्थापना कारणं किशोरचन्द्र पाढी महोदयाः समागताः सन्ति अत्र, तेषां स्मरणे स्याद् वा न वा, मम यः शोधबन्धः अस्ति तस्य शोधबन्धस्य परीक्षकाः एते एव आसन्। एतेषामेव अनुग्रहेण मया विद्यावारिधिः इति उपाधिरपि लब्धः। अतः तेषां पुरस्तात् पुनः एतादृशविषयस्य उपस्थापनेन पुनः तदेव छात्रत्वं संस्मरामि। तेषां चरणकमलेषु प्रणतिततिः निवेदयामि उभयोरपि आचार्ययोः। अपि च अत्र समुपस्थिताः सन्ति प्रोफेसर बुद्धेश्वर षडङ्गी महोदयाः, प्रोफेसर प्रशांत कुमार मोहला महोदयाः, डॉक्टर हरेकृष्ण पट्टजोशी महोदयाः अपि सन्ति। तेषां सर्वेषाम् अन्येषामपि ये अत्र विद्वांसः समुपस्थिताः सन्ति सर्वेभ्यः अपि मम नमांसि प्रणामान् विनिवेदयामि। विशिष्य मित्रवराय प्रियव्रताय महान् धन्यवादः एव कृतज्ञता एव समर्प्यते। अस्मिन् विषये उपस्थापनाय माम् आहूतवान् अस्ति सः महोदयः इति कारणेन विषयं प्रविशामः साक्षात्। इदानीं संगणकयन्त्रेण संस्कृतभाषायाः कस्तावत् सम्पर्कः भवेत् इत्यादि विषये बहुभ्यः दिनेभ्यः बहुत्र चर्चा प्रचलति इति शेमुषीमतां विदितमेव। यथा आचार्यैः पूर्वमेव उक्तं, प्रथमं तावत् अस्मिन् विषये प्रकाशः उपस्थापितः अमेरिका देशस्य संस्था नासा, तत्र AI मैगजीन् इति नाम्ना काचन पत्रिका प्रकाश्यते। तस्यां पत्रिकायां 1985 तमे वर्षे रिक ब्रिग्स इति नाम्ना कश्चन महोदयः इदं प्राथम्येन इमं विषयम् उपस्थापितवान्। ततः आरभ्य एतादृश विषयाणां चर्चा प्रारब्धा। तत्रापि व्याकरणे, न्यायशास्त्रे, मीमांसाशास्त्रे अपि च अलङ्कारशास्त्रे एतत् तत्र सम्बद्ध विषयत्वेन इंटरडिसिप्लिनरी स्टडी रूपेण संगणकेन समं विशिष्टमध्ययनं प्रचलति। अस्य विषयस्य द्विधा तावत् विभागः भवति। एकः विभागः भवति संस्कृत भाषायाः अवबोधे अथवा संस्कृत भाषायाः अवगमने कथं संगणकम् उपकारकं भवेत्, अस्मिन् विषये अपि कार्यं प्रचलति। यथा अद्यत्वे प्रायः सर्वे जानन्ति मेशिन् ट्रान्स्लेशन् अस्ति, ऑनलाइन ट्रान्स्लेटर्स् सन्ति। सः द्वितीयः भागः भवति, कथं संगणकाय संस्कृत भाषायाः उपयोगः भवितुमर्हति। तत्र संस्कृत भाषाया उपयोग इत्यनेन पदेन अथवा इत्यनेन वाक्येन एवं बोद्धव्यं, संगणके संस्कृत भाषा एव उपयुज्यते इति न मन्तव्यम्। स एकः विषयः, संगणके संस्कृत भाषा एव उपयुज्येत इत्येकः विषयः। एतदपेक्षया महत्वस्य अधिकमहत्वस्य विषयो भवति संस्कृत भाषायाः यद् भाषातत्त्वमस्ति। अस्माकं विविध शास्त्रेषु
शाब्दबोध प्रक्रिया या वर्तते एकस्य वाक्यस्य कीदृशः शाब्दबोधः भवितुमर्हति तद्विषये विविधेषु शास्त्रेषु ये विचाराः उपस्थापिताः सन्ति तेषां विचाराणां समधिकः उपयोगः संगणक शास्त्रे वर्तते। संस्कृत भाषायाः भाषातत्त्वम् अंगीकृत्य सर्वेषां भाषाणां बोधः संगणक दृष्ट्या उपस्थापनम् तदेव मुख्यम् उद्दिष्टमस्ति अस्य शास्त्रस्य। तदर्थम् अष्टाध्यायी ग्रन्थस्य पाणिनि विरचितस्य महान् आदरः एतादृश विषयेषु गवेषणं कुर्वताम्। विषयस्तु गभीरः वर्तते। सम्प्रति अत्र उपस्थाप्यते यः अंशः तस्य अंशस्य गभीरता तावती नास्ति, परिचयात्मकः एव अयं प्रस्तावः। अष्टाध्यायी ग्रन्थस्य सामान्य परिचयः अयमस्ति। सर्वे जानन्ति एव त्रिमुनि व्याकरणम् इति उच्यते। तत्र पाणिनि कृतानि सूत्राणि, कात्यायन कृतानि वार्तिकानि, महर्षि पतंजलि कृतं भाष्यम् इति उपस्थापनं वर्तते। षष्ठ सप्तम अष्टमाध्यायेषु यानि सूत्राणि षष्ठ सप्तम अष्टमाध्यायगतानि तानि सूत्राणि पूर्वसूत्राणां साहाय्येन अर्थोपकारकाणि भवन्ति। इदानीं किञ्चित् अन्यः कश्चन विषयः मध्ये प्रविश्यते। भारतीय विचारसरणिः या वर्तते, पाश्चात्य विचारसरणिः च या वर्तते, तयोर्मध्ये मूलगत भेदः नाम अस्माकं भारतीय विचारसरणिः भवति भाषाधारिता, पाश्चात्य विचारसरणिः भवति चिह्नाधारिता। कथमिति पश्यामः। इदानीं पाश्चात्य व्याकरणम् एवं रच्यते। आंग्ल भाषाया व्याकरणं भवतु, फ्रेंच भाषाया व्याकरणं भवतु, यत्तु विद्यालयेषु पाठार्थं किञ्चित् ग्रामर् पुस्तकं भवति तत् विषये न चर्च्यते। यत् हायर ग्रामर् इति उच्यते, लिंग्विस्टिक्स् इति उच्यते, तत्र एतादृशरूपेण ग्रामर् व्याकरणस्य रचना क्रियते। एतस्य बहु विस्तारं प्रति वयं न गच्छामः। एतदतिरिच्य इदमपि विचारयितुं शक्यते। इदानीं गणितं यत् क्रियते, पाश्चात्य गणितशास्त्रं, तत्र चिह्नानाम् उपयोगः अधिकः, किन्तु अस्माकं भारतीयं गणितशास्त्रं यदस्ति, लीलावती अस्ति, बीजगणितमस्ति, तत्र भाषायाः प्रयोगः। इतोपि सरलम् उदाहरणं पश्यामः। एकस्य वर्षस्य वर्षमानं लेखितुं वयं वदामः वसुचन्द्रभूमिते विक्रमसंवत्सरे एवं वसुचन्द्रभू एवं रूपेण वयम् एकस्याः संख्यायाः निर्देशं कुर्मः। किन्तु पाश्चात्ये तादृशरूपेण संख्या निर्धारणं नास्ति, साक्षात् चिह्नमेव लिख्यते। 1 2 इति डिजिट रूपेण एव लिख्यते। अतः पाश्चात्य विचार सरण्यनुसारं पाश्चात्य व्याकरण कौशलमपि एवं रूपेण एव उपस्थाप्यते। तत्रैव अष्टाध्याय्यां कथमस्ति, इको जणचि इति लिख्यते। इको जणचि संहितायाम् इति अधिकारः। इदानीं तस्य अर्थनिर्धारणं कथम् इति चेत् इकः तत्र षष्ठी वर्तते, एकवचनं वर्तते। जण प्रथमा विभक्तिः वर्तते। अच् सप्तमी विभक्तिः वर्तते। संहिता सप्तमी विभक्तिः वर्तते। अत्र लेखनकाले यथा लिखितं भवन्तः द्रक्ष्यन्ति, पश्यन्ति,
इकः इति पदमस्ति, ततः परं सिक्स् इति अस्ति, सिक्स् इत्यतः परं पुनः वन् इति अस्ति। एवमेव अचि इत्यत्र अचि इति पदमस्ति, तत्रापि सप्तमी वर्तते, ततः परं वन् इति अस्ति। अत्र इदं वन् वचनमिति न चिन्तनीयं, षष्ठी एकवचनमिति न चिन्तनीयम्। एवमस्ति, षष्ठ्याः पाणिनीयशास्त्रे बहुविधा अर्थाः भवितुमर्हन्ति। इको यणचि इत्यत्र षष्ठी वर्तते। कर्तुरीप्सिततमं कर्म, तत्र कर्तुः इत्यत्रापि षष्ठी वर्तते। किन्तु इको यणचि इति सूत्रे कर्तुरीप्सिततमं कर्म इत्यत्र कर्तुः स्थाने इति न भवति। यतः कर्तुरीप्सिततमं कर्म इति सूत्रे या षष्ठी, कर्तुः इत्यत्र या षष्ठी, तस्याः षष्ठ्याः अर्थः निर्धारितः वर्तते, निर्दिष्टः वर्तते। तस्यापत्यं, तत्र सूत्रे तस्य इति पदं वर्तते, तत्र षष्ठ्याः अर्थः निर्दिष्टः वर्तते। षष्ठ्याः तत्र जन्यजनक भाव संबंधः एव स्पष्टतया निर्धारितः। किन्तु इकः इत्यत्र कीदृशी षष्ठी, तत्र षष्ठ्यर्थः कः, जन्यजनक भावो वा, उपकार्योपकारक भावो वा, कार्यकारण भावो वा, एवं रूपेण स्पष्टता नास्ति। अतः सा षष्ठी अनिर्धारित संबंध षष्ठी इति उच्यते। इदानीम् अनिर्धारित संबंध षष्ठी इत्यस्य कृते वयं 6-1 इति लिखामः। एवं कुत्रापि जन्यजनक भाव संबंधः अस्ति चेत् 6-2 इति लेखिष्यामः। उपकार्योपकारक भावः अस्ति इति चेत् 6-3 इति लिखामः। क्रियाकारक भावः अस्ति चेत् कर्तुरीप्सिततमं, तत्र क्रियाकारक भावः अस्ति, तत्र 6-3 अथवा 6-4 एवं रूपेण तस्य एकम् अंकदानं क्रियते उपस्थापनार्थं, संगणकीय रीत्या उपस्थापनार्थं। तथैव अचि संहितायाम् इति पदद्वये अपि सप्तमी वर्तते। तत्र अचि इत्यत्र औपश्लेषिक सप्तमी, संहितायाम् इत्यत्र विषय सप्तमी। एवं तस्य अवबोधार्थं 7-1, 7-2 एवं रूपेण लिख्यते। एवं यत् पूर्वमस्माभिः दृष्टम् इको यणचि इति पदं सूत्रं, तस्य सूत्रस्य आधुनिक संगणक रीत्या अथवा गणित शास्त्र रीत्या एवं रूपेण उपस्थापनं शक्यमस्ति। इदानीम् इक यण अच इति पदानि सन्ति, संहिता इति पदमस्ति, 4 पदानि सन्ति। एतेषां पदानां कः अर्थः, बोधः कथं भवेत्, तत्र कथं ज्ञातव्यं, तदर्थं संज्ञानां परिभाषाणां च उपयोगः। कौशलं कीदृशमस्ति? कौशलमस्ति, इकः इति एकं पदमुक्तं, तत्र षष्ठी विभक्तिर्वर्तते। तस्याः षष्ठ्याः अनिर्धारित संबंधः अर्थः, अनिर्धारित संबंधः अर्थः अस्ति चेत् षष्ठी स्थाने योगा इति परिभाषानुसारं स्थाने प्रसंगे इति पदं तत्र उपतिष्ठते। स्थाने इति पदम् आगच्छति चेत् स्थानेन्तरतमः इति परिभाषया सदृशतमः इति पदम् उपतिष्ठते। औपश्लेषिकाधार सप्तम्यन्तं पदमस्ति चेत् निर्दिष्टे पूर्वस्य इति पदद्वयम् अनुवर्तते, उपतिष्ठते। एवं रूपेण इको यण अचि इति एकं सूत्रं यत्र पदत्रयं वर्तते, तस्तेन पदत्रयेण एतावान् अर्थः समागच्छति। अचि निर्दिष्टे पूर्वस्य इकः प्रसंगे सदृशतमः यण संहिता विषये इति एतावान् अर्थः, तस्मात् पदत्रयादेव संगच्छते।
तत्र पुनः अचि अच इक यण एतेषां पदानाम् अर्थबोधः टेक्निकल टर्मिनोलॉजी द्वारा भवति। आदिरन्त्येन सहेता इति सूत्रेण एतेषां पदानाम् अर्थबोधो भवति। एवञ्च यः सम्पूर्णः अर्थः अत्र उपतिष्ठते सः भवति अ आ इ उ रि एवं रूपेण यावन्तः स्वरवर्णाः सन्ति तेभ्यः स्वरवर्णेभ्यः अव्यवहितपूर्ववर्तिनः ये इकाराः उकाराः ऋकाराः लिकाराः सन्ति तेषां स्थाने उच्चारण स्थानस्य साम्यमनुसृत्य य र ल व एते चत्वारः वर्णाः आदेशाः भवन्ति। तत्र संगणकरी दृष्ट्या उच्यते सब्स्टिट्यूशन इति उच्यते। यत् आसीत् तस्य स्थाने अन्यदागच्छति। एतदपि एकं संगणकीयं तन्त्रमस्ति सब्स्टिट्यूशन। एवं आगम विषये प्रत्यय विषये सर्वेषां विषये एवं संगणकीय टर्मिनोलॉजी द्वारा व्याख्यानं शक्यमस्ति। एवञ्च आहत्य एतावान् अर्थः केवलम् इको यण अचि इति पदत्रयेण भगवता पाणिनिना उपस्थापितम्। इदानीम् अस्य सम्पूर्णस्यापि व्याकरणस्य आधारभूतानि सूत्राणि भवन्ति शिवसूत्राणि। शिवसूत्राणि सेट् इति गणितशास्त्रे कश्चन विषयः सेट् इति उच्यते। तन्नाम समानजातीयानां वस्तूनां समुदायः। शिवसूत्राणि अपि सेट् रूपेण रचितानि सन्ति। तत्र अल् इति एकं सेट् भवति अकारमारभ्य लकारपर्यन्तं। तस्य सबसेट् रूपेण असंख्येयानि भवितुमर्हन्ति सबसेट्स्, किन्तु 24 सबसेट्स् व्याकरणे उपयुक्तानि सन्ति अच् हल् अण् इण् अक् एवं रूपेण। तस्य व्याकरण तत्र कंप्यूटर अथवा सेट् सबसेट् रीत्या एतादृश रूपेण तस्य उपस्थापनमपि क्रियते। तृतीयः विषयः भवति अनुबन्धः। अत्र केषाञ्चन प्रत्ययानां सूची वर्तते अण् क ण श हश् एवं। यदि सूक्ष्म दृष्ट्या विचार क्रियते तर्हि अण् अपि च क अपि च ण त्रिषु प्रत्ययेषु कोऽपि भेदः नास्ति। कुतः इत्युक्ते सर्वत्रापि प्रयोगे अ इत्येव श्रूयते। नाम प्रत्ययस्तु अ, प्रयोगे तु अकारः श्रूयते, किन्तु अण् क ण श एतेषां परस्पर भेदः वर्तते। कथं भेदः वर्तते? अत्र पश्यामः। कृत् प्रकरणे 17 प्रत्ययाः सन्ति येषां रूपं स्वरूपं भवति अ। भेदकाः भवन्ति अनुबन्धाः। उदाहरणार्थम् इदानीं ज्वाला इत्यत्र ण प्रत्ययः अस्ति। कुंभकारी इत्यत्र अण् प्रत्ययः अस्ति। उभयत्रापि णकार एव अनुबन्धः। णकारः अनुबन्धः अस्ति इति कारणेन नकारानुबन्धकस्य अप्रत्ययस्य सहयोगे धातोः वृद्धिः क्रियते। कुंभकार इत्यत्र ऋकारस्य वृद्धिः क्रियते, ज्वल धातोः अकारस्य वृद्धिः क्रियते, ज्वाल इति भवति। किन्तु अण् इत्यत्र णकारः अकारात् परः वर्तते। तस्मात् पिड्ढाणै इति सूत्रेण तत्र
नी प्रत्ययं कृत्वा कुंभकारी इति स्त्रियां रूपम ज्वाला इत्यत्र ज्वल धातोः न प्रत्यये स एव णकारः अनुबन्धः किन्तु अकारात् पूर्वः अस्ति इति कारणेन तत्र ज्वाला इत्यत्र टाप् क्रियते। इदानीम् अयमेव विषयः यदि सङ्गणकरीत्या उपस्थापनीयं स्यात् तर्हि प्रत्येकं भिन्नं भिन्नं तस्य डेटाबेस् अस्माभिः कर्तव्यं भवति। प्रत्येकं भिन्नं भिन्नं डेटाबेस् इत्यस्य अयमर्थः ण प्रत्यय सहयोगेन यावन्ति प्रातिपदिकानि उत्पन्नानि भवन्ति तेषां सर्वेषाम् एकं डेटाबेस् कर्तव्यम्। अनन्तरं वक्तव्यम् एतेभ्यः प्रत्ययेभ्यः औचित्यं वर्तते। कीदृशम् औचित्यम् इत्युक्ते इदानीं कवर्गः आदौ संस्थापितः यतः कवर्गः कण्ठ्यः भवति कण्ठादुच्चारितः ततः परं तालु च वर्गे ततः परं मूर्धाट्ट वर्गे ततः परं दन्ताः तन्नाम मुखस्य आभ्यन्तरभागात् बाह्यभागं प्रति आगमनकाले येन क्रमेण उच्चारणस्थानानि सन्निवेशितानि सन्ति मुखे प्रकृत्या एव भगवता एव तद्रीत्या एव एतेषां वर्णानामपि क्रमः निर्धारितः। इदानीं क ख ग घ ङ तत्रापि पञ्चवर्णाः सन्ति तत्रापि व्यत्यासः भवितुमर्हति वा न वा। आदौ गकारम् उच्चार्य ततः परं खकारः ततः परं ककारः इति कुतो नोच्यते। तत्रापि बाह्यप्रयत्नम् अनुरुध्य वर्णानां क्रमः निर्धारितः वर्तते। एवं य र ल व श ष स ह अत्र सर्वत्रापि भाषातात्विक रीत्या अथवा उच्चारण रीत्या कश्चित् क्रमः उपस्थापितः। तेन क्रमेण एव वर्णमाला विस्तृता वर्तते। आधुनिक भाषायां वक्तव्यं चेत् साइंटिफिकली वैज्ञानिक पद्धतिमनुसृत्य वर्णमाला सुसज्जिता अस्ति। तं क्रमम् उल्लङ्घ्य शिवसूत्रेषु कश्चन अन्यः क्रमः उपस्थापितः। तस्य क्रमस्य औचित्यं किम्? तत्र जॉर्ज कार्डोना महोदयेन हिस्टोरिकली ऐतिहासिकतया अस्य औचित्यं विचारितं। फ्रीस् चाल् महोदयेन भाषातात्विकरीत्या अपि अस्य औचित्यं विचारितं। किपर्स्की महोदय पॉल किपर्स्की महोदयेन लॉजिकली वेब्की पीटर्सन महोदयया मैथमेटिकली तस्य एतेषाम् एकैकः एव महान् प्रबन्धः वर्तते। एतादृशविषयेषु तेषामपि अध्ययनम् अस्माभिः कर्तव्यम्। इदानीं स्टॉल महोदयस्य यदि पश्यामः तर्हि तत्र शिवसूत्राणां तावत् यदि सन्निवेशं पश्यामः तर्हि दृश्यते शिवसूत्रेषु मुख्यतः प्रयत्नम् अनुसृत्य प्रयत्नम् अनुरुध्य वर्णानां विन्यासः कृतः वर्तते। अन्य रूपेण अपि शिवसूत्राणां विन्यासः शक्यो वा न वा अवश्यमेव शक्यते। तर्हि कतिभिः रूपैः अथवा कतिभिः प्रकारैः एवं शिवसूत्राणां रचना शक्या अस्ति। इदानीम् अ इ उण् रीलिक् एवम् अस्ति खलु। तत्र इ उ अण् इति वक्तुं शक्यते अ उ इण् इति वक्तुं शक्यते उ इ अण् इति वक्तुं शक्यते। एवं रूपेण परमुटेशन कॉम्बिनेशन यदि क्रियते तर्हि कति प्रकाराः भवितुमर्हन्ति। अस्य सज्जीकरणस्य अस्माकं कल्पनातः अपि बहिर्वर्तते। 12 मिलियन इति उच्यते। तन्नाम 20 लक्षाधिक 1 कोटि प्रकारैः वर्णाः सज्जीकर्तुं शक्यते। तत्र पीटर्सन महोदया प्रमाणयति इदानीं शिवसूत्रस्य यः क्रमः वर्तते सः क्रमः लघुतमः वर्तते। तन्नाम अत्र एकस्य अपि वर्णस्य यदि व्यत्यासः क्रियते इदानीम् अ इ उण् इति अस्ति तत्स्थाने यदि केवलम् इ उ अण् इति क्रियते
एकस्य वर्णस्य व्यत्यासः क्रियते चेत् इदानीं 240 प्रत्याहारैः सम्पूर्णव्याकरणस्य रचना कृता, तदा इतोपि बहूनां प्रत्याहाराणाम् अधिकतया ग्रहणं कर्तव्यं भविष्यति। 20,00,000,000,000 अयं क्रमः लघुतमः क्रमः भवति इति प्रमाणितमस्ति पीटर्सन् महोदयया। अनुबन्धानां विषये अस्माभिः किञ्चित् चर्चितमेव। अपरः कश्चन विषयः वर्तते विरोधपरिहारः। विरोधपरिहारस्य विषये एतत्तु प्रायः सर्वेषां ज्ञातचरमेव अस्ति। इदानीं यत् प्रत्ययः तत्र अचो यत् इति सूत्रमस्ति। अचो यत् इति सूत्रानुसारं कृ धातुः ऋकारान्तः अजन्तः वर्तते, अतः कृ धातोः यत् प्रत्ययो भवितुमर्हति। किन्तु रिहलोर् नियत् इति सूत्रेण उच्यते कृ धातोः ण्यत् प्रत्ययो भविष्यति। इदानीम् अत्र विरोधः। विरोधस्य परिहारः कथं क्रियते? तत्र व्याकरणशास्त्रस्य स्वकीय परम्परा वर्तते एव। सङ्गणकदृष्ट्या कथं क्रियते? तत्र नियमद्वयम् उच्यते। एकं भवति लाङ्गेस्ट् मैच इति भवति, एकं भवति प्रेसिडेन्स् इति रूल्, प्रेसिडेन्स् रूल् इति नाम्ना। एतदुभयमपि बहु गवेषणानन्तरं सङ्गणकशास्त्रिभिः एतद् विरोध परिहारस्य क्रमद्वयम् आविष्कृतं। भगवता पाणिनिना सङ्गणकस्य आविष्कारादपि शतशतवर्षेभ्यः पूर्वम् एतादृश क्रमाणां प्रयोगः कृतः वर्तते। पाणिनिना पाणिनीयव्याकरणे त्रिधा तावत् विरोधपरिहारक्रमो वर्तते। एकं तु परत्वस्य, उत्तरोत्तरबलीय, तत्र नित्य अंतरंग अपवाद इत्येतेषां विचारेण, अपि च असिद्धत्वं। तत्रापि असिद्धत्वस्य पुनः त्रिधा प्रयोगः प्राप्यते। षत्वतुकोरसिद्धः इति एकः, असिद्धवदत्राभाद् इत्येकः, पूर्वत्रासिद्धं यदि सूक्ष्मेक्षिकया परिशीलयामः तर्हि दृश्यते त्रिषु अपि स्थलेषु असिद्धत्वस्य एव किंचित स्वल्पः भेदः वर्तते। पूर्वत्रासिद्धम् इत्यत्र यादृशम् असिद्धत्वम्, असिद्धवदत्राभाद् इत्यत्र तादृशम् असिद्धत्वं नास्ति। पूर्वत्रासिद्धम् इत्यत्र किं भवति? परसूत्राणां तावत् उपस्थितिरेव नास्ति। नाम पूर्वसूत्रदृष्ट्या परसूत्रं नास्ति एव। असिद्धवदत्राभाद् इत्यत्र न भवति। असिद्धवदत्राभाद् इत्यत्र यत् सूत्रं पूर्वं प्रवर्तते ततः परं परसूत्रस्यापि प्रवृत्तिर्भवितुमर्हति, पूर्वसूत्रस्यापि प्रवृत्तिर्भवितुमर्हति। एकं सूत्रं प्रवृत्तं चेत् अन्यत् न प्रवर्तते। परतरसूत्राणि न सन्ति इत्येवं विचारः नास्ति। पूर्वत्रासिद्धम् इत्यत्र अस्ति, तथैव षत्वतुकोरसिद्धः इत्यत्रापि किञ्चित् वैशिष्ट्यमस्ति एतद्वयापेक्षया। इदानीं प्रोग्रामिंग कथं भवति? प्रोग्रामिंग एवं रूपेण भवति। संगणके एकं किमपि कार्यम्, एकं किमपि आउटपुट अस्माकम् अपेक्षितं, तत्र आदौ इनपुट दीयते, अनन्तरं नियमाः उच्यन्ते। इदानीम् इनपुट मध्ये एकस्य नियमस्य प्रवेशः कारितः, तेन तद् यद् इनपुट अस्ति तस्य किञ्चित् परिवर्तनं सिद्धम्। इदानीं द्वितीयस्तरे तदेव यद् पूर्वतन इनपुट इत्यस्य आउटपुट अस्ति तत्रैव पुनः अन्यः विधिः संलग्नो भवति। पुनः तत्र यद् आउटपुट आगच्छति पुनः तृतीयस्य विधेः तत्र प्रयोगः क्रियते। एवं अन्ततो गत्वा यदा एकम् आउटपुट आगच्छति यत्र उपरि निर्दिष्टानां विधीनां
कस्यचिदपि विधेः प्रयोगः न शक्यः तदा तत् फाइनल आउटपुट इति उच्यते। तदर्थं प्रोसेसिंग इति वयं वदामः, प्रोसेसिंग भवति, प्रोसेसिंग इदमेव अस्ति। बहवः विधयः निर्दिष्टाः सन्ति, तेषु विधिषु कतरः विधिः एकस्मिन् सोपाने प्रयुज्यते। इदानीं तस्य विधेः प्रयोगात् परं पुनः अन्यस्य विधेः प्रयोगः भवितुम् अर्हति वा न वा? यदि प्रयोगो भवितुम् अर्हति तर्हि विधेः प्रयोगः कर्तव्यः, अग्रे गन्तव्यम्। अन्ततो गत्वा यदा एकस्यापि विधेः प्रयोगो भवितुम् नार्हति तदेव फाइनल आउटपुट इति उच्यते। अत्रापि एवमेव प्रक्रियामनुसृत्य परिनिष्ठितं रूपमिति उच्यते, यत्र एकमपि सूत्रं प्रयोगं नार्हति। एवमस्ति आरम्भतः अष्टाध्याय्याः प्रथमसूत्रम् आरभ्य सर्वेषां सूत्राणां कस्यचिदेकस्य सूत्रस्य प्रयोगो भवितुम् अर्हति वा न वा? यदि एकस्यापि सूत्रस्य प्रयोगो भवितुम् अर्हति तर्हि तस्य प्रयोगं कृत्वा तृतीय सोपानं प्रति आगच्छति। पुनः तृतीय सोपाने यत् प्राप्तं तत् पुनः अत्र आनीयते। द्वितीय सोपानात् पूर्वम् आनीय तत्र पुनः अष्टाध्याय्याः प्रथमतः सर्वाणि सूत्राणि परिशील्यन्ते। कस्यचिदेकस्य सूत्रस्य यदि प्रयोगः भवितुम् अर्हति तर्हि तत् सूत्रं प्रयोज्य तत्र यद् रूपं प्राप्तं तत् पुनः चतुर्थ सोपाने एवं रूपेण आवृत्तिः क्रियते। पुनः पुनः सर्वेषां सूत्राणाम् आवृत्त्या एव पदानि साध्यन्ते। एतद् लूप इति उच्यते। पाणिनि महोदयेन विशिष्टः उपक्रमः कृतः असिद्धप्रकरणे। असिद्धप्रकरणे किं कृतम्? अत्र पश्यन्ति क्री कुरु अन्ति, तत्र कुर्वन्ति इति दशायां रेफः वर्तते, ततः परं वकारः वर्तते, ततः परम् अकारः वर्तते, नकारः वर्तते। इदानीम् अयं यः नकारः अस्ति अस्य नकारस्य रेफात् परं वकार अकाराभ्यां व्यवधानमस्ति इति कारणेन अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रेण णत्वं प्राप्तमस्ति, नश्चापदान्तस्य झलि इति सूत्रेण अनुस्वारोऽपि प्राप्तः वर्तते। इदानीं असिद्ध प्रकरणे इदं सूत्रद्वयमपि पठितमिति कृत्वा अट्कुप्वाङ्नुं व्यवायेपि इति सूत्रं नैव प्रवर्तते। किं प्रवर्तते? नश्चापदान्तस्य झलि इत्येव प्रवर्तते। अत्र लूप नास्ति। कथं लूप नास्ति? इदानीं नश्चापदान्तस्य झलि इति सूत्रं प्रवर्त्य नकारस्य स्थाने अनुस्वारः कृतः। अनुस्वारात् परं ययि परसवर्णः इति सूत्रेण तस्य अनुस्वारस्य स्थाने नकारः भवति। इदानीम् अनुस्वारस्य ययि परसवर्णः इति सूत्रमस्ति 8458, तस्य प्रवृत्ते परं पुनः 842 इति न प्रवर्तते। अर्थात् यद् अत्र वयं दृष्टवन्तः लूप भवति तद् लूप कियत् पर्यन्तं भविष्यति? सपादसप्ताध्यायी पर्यन्तं लूप भविष्यति। सपादसप्ताध्यायी पर्यन्तमेव प्रतिसूत्रं सर्वेषु सोपानेषु परीक्षा कर्तव्या। एककालं कुर्वन्ति इत्यत्र एव चिन्तयन्तु। कुर्वन्ति इत्यत्र एव सपादसप्ताध्यायी सूत्रम् एकमपि न प्रवर्तते, ततः परमेव त्रिपादी सूत्राणां प्रवृत्तिर्भवितुमर्हति। तत्र लूप नास्ति। एकवारम् एकं सूत्रं प्रवृत्तं चेत् अग्रे ततः पूर्वतन सूत्राणां प्रवृत्तिः न परीक्षणीया, अग्रिम सूत्राणामेव प्रवृत्ति परीक्षणीया। तेन किं भवति? अनुस्वारस्य ययि परसवर्णः इति सूत्रेण अनुस्वारस्य स्थाने नकारः कृतः। इदानीं 8458 इत्यतः परतराणि यानि सूत्राणि केवलं तेषामेव परीक्षा कर्तव्या। तेषां यदि प्रयोगः भवितुमर्हति तर्हि कर्तव्यम्, अन्यथा इदमेव पदं परिनिष्ठितं रूपम् इति उच्यते। एवं रूपेण भगवता पाणिनिना अष्टाध्यायी ग्रन्थे एव भागशः लूपिंग अपि स्थापितं,
भागशः लूप फ्री अपि स्थापितम्। लूपिंग भवति चेत् तत्र प्रोसेसिंग प्रक्रियायां समयः श्रमश्च अधिकः गच्छति। लूप फ्री अस्ति चेत् समयः श्रमश्च अल्पः भवति। अतः कुत्र लूपिंग कर्तव्यं कुत्र लूप न कर्तव्यं तदपि अत्यन्तं सूक्ष्मेक्षितया विचार्य एव संगणकशास्त्रिभिः प्रयुज्यते। भगवता पाणिनिना तादृशमपि सूक्ष्मेक्षितया विचार्य एतादृशाः प्रयोगाः कृताः। एवम् असिद्धवदत्राभादित्यत्रापि एतादृश विचाराः उपस्थापयितुं शक्यन्ते। पाणिनीय व्याकरणस्य ईदृशं वैशिष्ट्यम् अवलोक्य एव प्रायः भाषातत्त्वस्य अत्यन्तं प्रसिद्धः विद्वांसः ब्लूमफील्ड महोदयः ते उक्तवन्तः ग्रेटेस्ट मोन्युमेंट ऑफ ह्यूमन इंटेलिजेंस इति। अपि च पॉल कीपर्स्की महोदयेन उक्तं यदस्माकं अत्यन्तं विचारणीय अयम् अत्यन्तं विचारणीयः अंशः अस्ति। सः महोदयः कथयति many of the insights of Panini's grammar still remain to be recaptured. पाणिनिना यादृशानि तन्त्राणि यादृशाः उपायाः अस्माकं पुरस्ताद् उपस्थापिताः सन्ति। संगणकशास्त्रिणः तस्य बहूनाम् अंशानामेव एतावत्पर्यन्तं बोधः एव न जातः। तद्विषये अस्माभिः बहुधा इतोपि विचारः कर्तव्यः, शोधः कर्तव्यः, गवेषणं कर्तव्यं। यत् आरम्भे एव आचार्याः उक्तवन्तः। पी स्टाल महोदयेन उक्तं जीनियस फ्रॉम whom linguists are still able to learn। पाणिनि महोदयः तादृशः विद्वान् वर्तते, मनीषी वर्तते, जीनियस वर्तते। येभ्यः इदानीमपि लिंग्विस्ट भाषातत्त्वविद्भिः बहु शिक्षणीयमस्ति इति स्टाल महोदयेन उच्यते। जेरेड ह्युएट महोदयस्य वचनम् एते महोदयाः एतैः महोदयैः सह अस्माभिः कार्यमपि कृतमस्ति। प्रियव्रत महोदयः अपि प्रायः एतेषां दर्शनं प्राप्तवन्तः, एभिः सह कार्यं कृतवन्तः इति चिन्तयामि। एते इनरिया इति गणितशास्त्रस्य सर्वश्रेष्ठ अनुष्ठानमस्ति प्यारिस् नगरे। समग्र पृथिव्याः एव श्रेष्ठतम गणित अनुष्ठानं। ते महोदयाः अत्र कंप्यूटर साइंटिस्ट सन्ति। ते वदन्ति आई क्लेम पाणिनि महोदय आचार्याणां विषये उच्यते। आई क्लेम ही वाज द फर्स्ट इन्फॉर्मेटिशियन IT स्पेशलिस्ट, फर्स्ट इन्फॉर्मेटिशियन 24 centuries बिफोर कंप्यूटर्स केम इन्टू एक्सिस्टेंस। कंप्यूटर इत्यस्य आविष्कारादपि 420 वर्षेभ्यः पूर्वम् अयं महोदयः इन्फॉर्मेशन साइंस विषये विशिष्टं कार्यं कृतवान् अस्ति पाणिनि महोदयः। एवं अस्य अत्र उपस्थापने मया विशिष्य रामकृष्णमाचार्युलु महोदयानाम् अपि च अम्बा कुलकर्णी महोदयानां नाम विशिष्य स्मर्यते। अपि च अत्र सभायां ये उपस्थिताः विशिष्य हरे कृष्ण शतपथी महोदयाः अस्माकम् अत्यन्तं पूज्याः आचार्याः, प्रोफेसर किशोर चंद्र पाढ़ी महोदयाः पूज्यपादाः, अपि च बुद्धेश्वर षडंगी महोदयाः, प्रशांत कुमार महोला महोदयाः, हरे कृष्ण पट्टजोशी महोदयाः अपि सन्ति। तेषां सर्वेषामपि चरणकमलेषु प्रणतिततिः विनिवेद्य सभायै सभापतये श्रोतृभ्यः च कार्तज्ञ कुसुमानि समर्प्य अत्रैव विरमामि। सर्वेभ्यो नमः। नितान्तं कृतकृत्याः वयम् आचार्याणां राकेश दास महोदयानां एतादृश गंभीर व्याख्यानेन नूनं पाणिनीयं यद् व्याकरणं तत् नूनं वैज्ञानिकम् इति यद्यपि बहुधा उच्यते तथापि तत् कीदृशं वैज्ञानिकम् इति अद्य अत्र अस्माभिः साक्षात्कृतम्। तत्र संगणक विज्ञाने यानि पारिभाषिक पदानि अथवा या प्रक्रिया उपयुज्यते सा प्रक्रिया पाणिनिना पूर्वमेव उपयुक्ता वर्तते। यथा लूपिंग इत्यादिकम् आचार्यैः उक्तम्। अनन्तरं तद्
इंटेलिजेंस इत्यादिकम् उक्तं। तत् पारिभाषिकाणि यानि अपि पदानि भवन्ति तानि सर्वाणि अपि प्रकारान्तरेण महर्षिणा पाणिनिना उपयुक्तानि सन्ति। अतः संगणकविज्ञानाय इदं व्याकरणं पाणिनीयं व्याकरणम् अत्यन्तम् उपयोगी भवति इति बहुधा प्रमाणितं। तद्दिशि कार्यं च चलति। तत्र अमी आचार्याः अपि सिद्धहस्ता राकेशदासवर्याः अस्मन् मित्रमणयः एतादृशकार्येषु नितान्तं निरताः भवन्ति। अद्य अस्मान् उद्बोधितवन्तः इति कृत्वा तेभ्यः सप्रणति अत्र कार्तज्ञं विनिवेदयामः। सम्प्रति अत्र उपस्थिताः सन्ति पर्यवेक्षकत्वेन आचार्याः पीतपातञ्जलजलाः इत्येव वक्तुमिच्छामि। किशोरचन्द्र पाढीवर्याः अस्माकं समीक्षकाः, तानः अस्मान् सर्वान् अनुगृह्णन्तु इति आचार्याः पाढीवर्याः। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। परमसम्माननीयाः अस्य कार्यक्रमस्य अध्यक्षाः माननीयाः कुलपतितराः विशिष्टाः साहित्यिकाः आचार्य हरेकृष्ण सत्पथि महोदयाः, अद्यतन कार्यक्रमस्य व्याख्यातारः वैयाकरणमूर्धन्याः डॉक्टर राकेशदास महोदयाः, अत्र संयोजकाः डॉक्टर प्रियव्रत मिश्र महोदयाः, प्रोफेसर प्रशांत कुमार महला महोदयाः, प्रोफेसर बुद्धेश्वर षडंगी महोदयाः, समुपस्थिताः विद्वांसः विदुषश्च। मन्ये एतत् 170तमं व्याख्यानम् अद्य जातं। बहु कष्टं सोढ्वा अयं कार्यक्रमः प्रचलति। एवं च महती प्रशंसा अपि अधुना जायते भारतवर्षे। एतादृशः कार्यक्रमः विरलः भवति। सर्वं शास्त्रम् आधारीकृत्य व्याख्यानं प्रचलति। एतद् अनन्तरं साहित्यशास्त्रं समाश्रित्य व्याख्यानं प्रचलिष्यति। भवतु नाम अद्य यः आलोच्य विषयः आसीत् सतु नूतनः विषयः संगणक विषयं समाश्रित्य व्याख्यानं जातं। संगणकयन्त्रे संस्कृत भाषायाः संस्कृत व्याकरणस्य च कीदृशी भूमिका अस्ति, का उपयोगिता वर्तते, एतद् आश्रित्य अस्माकम् अतिप्रियाः डॉक्टर राकेशदास महोदयाः सम्यक्तया व्याख्यातवन्तः। एवं च अष्टाध्यायी ग्रन्थस्य कीदृशी वैज्ञानिकता वर्तते तत् आश्रित्य व्याख्यानं प्रदत्तम्। अधुना संगणकयन्त्रे याः भाषाः उपयोगिताः वर्तन्ते एवं च यत् टेक्निक् वर्तते तत् सर्वं बहुकालात् पूर्वं पाणिनिना कथं कल्पितं तदेव उपस्थापितं। तत्र अनुबन्धानां प्रत्याहाराणाम् अधिकारस्य अनुवृत्तेः कथम् आवश्यकता वर्तते
तत्प्रतिपादितम् एवं च व्याकरण शास्त्रे परवलीयत्वम् असिद्धत्वम् इत्यादयः ये नियमाः सन्ति तेषां नियमानां सम्यक् उपयोगः कथं संगणकयन्त्रमाध्यमेन भविष्यति एतत् सर्वं तैः अतीव सूक्ष्मतया प्रतिपादितम्। अधुनापि भारतवर्षे बहुत्र कार्यं प्रचलति। कारक प्रकरणं समाश्रित्य IIT कानपुर मध्ये बहु कार्यं जातं, मन्ये समाप्तिः न जाता इति। एवं च अस्माकं ये गुरवः राकेश दास महोदयाः अपि उक्तवन्तः, प्रोफेसर रामकृष्ण आचार्यलु महोदयाः बहूनि कार्याणि कृतवन्तः। मयापि दृष्टं समीक्षितम् अपि। तिरुपतौ राष्ट्रीय संस्कृत विश्वविद्यालये संधि प्रकरणम् आश्रित्य समास प्रकरणम् आश्रित्य कार्यं जातमेव। तत्र मया किमपि काठिन्यम् अनुभूतम्, यद्यपि तत्र अष्टाध्यायीस्थसूत्राणां सन्निवेशः तैः कृतः, किन्तु अपवादविषये कुत्रचित् काठिन्यम् आसीत्। यथा अमी अत्र इत्यत्र इकोजनिति सूत्रस्य प्रवृत्तिर्भवति, प्रवृत्तिसंज्ञास्य तर्हि प्रकृतिभावो भवति, तत्र तु सन्देहः एव। एवं प्रकारेण कुत्रचित् तत्र काठिन्यम् आसीत्, परन्तु बहु कार्यं प्रोफेसर रामकृष्णाचार्य महोदयैः कृतं। तेषां गमनान्तरं मन्ये कार्यं न प्रचलति, मम सम्यक् ज्ञानं नास्ति, तत्र अधुना चलति न वा अहं न जाने, किन्तु समास विषये सन्धि विषये बहु कार्यं तैः कृतम्। अस्तु नाम तर्हि सर्वैः उक्तं संस्कृत भाषा संगणक भाषा भवति, एवं च अतीव उपयोगिनी भाषा भवति। According to research, NASA claims that Sanskrit, the ancient Hindu language, is the most suitable language to develop computer programming for their artificial intelligence program. The grammar also makes Sanskrit suitable for machine language and even artificial intelligence. व्याकरणस्यापि महती उपयोगिता अस्ति इति तैः स्वीकृतं। नेचुरल लैंग्वेज कन्वर्सन इन्टू मेन्सिन लैंग्वेज एतत् आवश्यकं वर्तते। राकेश दास महोदय अपि उक्तं, प्राकृतिक संभाषण निमित्तं जान्त्रिक भाषा निमित्तं तत्र कथं प्राकृतिक भाषया संभाषणं भविष्यति एतत् तैः उक्तं। एवं च नासा वैज्ञानिकैः अपि प्रतिपादितं, the strict grammar rules, syllables and words have reduced ambiguity, making the literal meaning word and sentence. एवं तैः उक्तं, logical relation with scientific precision जत वर्तते, अर्थात वैज्ञानिक शुद्धता सहितः यः तार्किक संबंधः वर्तते तत् सर्वं संस्कृत व्याकरणे वर्तते इति तैः अंगीकृतम्। अस्तु नाम, किन्तु यत्तत् कार्यं जातं पुनरपि अग्रे किं भविष्यति तदर्थम् अपि चेष्टा करणीया। एवं च सॉफ्टवेयर शुड हैव बीन रिटन
by Sanskrit, अन्यथा अस्मिन् विषये अग्रगतेः नैव भविष्यति। भवतु नाम बहु परिश्रमं कृत्वा राकेशदास महोदयेन सम्यक्तया विषयस्य उपस्थापनं कृतं। विशेषतः अष्टाध्यायी ग्रन्थस्य वैज्ञानिकत्वं तैः संसाधितम्। अतएव ते सर्वदा धन्यवादार्हाः भवन्ति। एवं च तत्र सर्वेभ्यः आयोजकेभ्यः उपस्थितेभ्यः विद्वद्भ्यः कृतज्ञतां धन्यवादं च विनिवेद्य विरमाम्यहम्। धन्यवाद। नितान्तम् अनुगृहीताः वयम् आचार्याणाम् आशीर्वादेन। प्रतिरविवासरम् अस्माभिः अत्र श्रूयते कथंकारं शास्त्राणां महत्त्वमस्ति। साम्प्रतिककाले च शास्त्रस्य कथं संगणकदृष्ट्या महत्त्वमस्ति इति अस्मिन् प्रसंगे आचार्यैः उक्तम्। अतः तेषां पादपङ्कजयोः प्रणतिततीः विनिवेद्य कार्तज्ञं च विनिवेद्य सम्प्रति अहं कार्यक्रमस्यास्य समन्वयकान् आचार्यान् बुद्धेश्वर षडङ्गिवर्यान् अनुरुन्धे यद् आगामिने रविवासरे व्याकरण श्रृङ्खलायाः अस्याः अन्तिमं सत्रं भविष्यति, संख्याः भविष्यन्ति इति उद्घोष्य ततः सर्वेषां कार्तज्ञं च उक्त्वा शान्तिमन्त्रेण सभामिमां समापयन्तु इति आचार्याः षडङ्गिवर्याः। अस्तु, धन्यवादाः प्रियव्रत महोदय। महता श्रमेण अद्य कार्यक्रमः भवद्भिः परिचालितः। अहं तु मार्गे अस्मि। अस्तु, तथापि व्यासश्री परिवारस्य यत् ज्ञानगङ्गा प्रवहति सा धारा कदापि छिन्ना न स्यात्, कुत्रापि पिहिता न स्यात्। एतदर्थं कार्यक्रमः अस्माभिः परिचाल्यते सर्वेषां सहयोगेन। अद्य तु 71तमं व्याख्यानं जातम्। आगामिनि सप्ताहे यद् व्याख्यानं भविष्यति तद् व्याख्यानं भवति व्याकरणशास्त्रस्य अन्तिमव्याख्यानम्। उपसंहाररूपेण व्याख्यानमिदं भविष्यति। सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतिचराः इदानीं काशी हिन्दू विश्वविद्यालय संस्कृत विभागीयाः मुख्याः आचार्याः गोपबन्धु मिश्र महोदयाः अस्माभिः आमन्त्रिताः सन्ति। ते महोदयाः आगत्य अस्य उपसंहार भाषणम् उपस्थापयिष्यन्ति। प्राच्य पाश्चात्य व्याकरण परम्पराम् इति विषयमुदरीकृत्य अद्य तु महता श्रमे राकेशदास महोदयेन एकः नवीनः विषयः अस्माकं पुरस्तात् उपस्थापितः। अस्माकं ज्ञानगङ्गाधारायाः कश्चन तरङ्गः यूट्यूब् मध्ये सम्पूर्णं विश्वमेव पश्यति द्रक्ष्यति च। महान्तः विद्वांसः अत्र संयुक्ताः सन्ति। अतः वयं सर्वे कृतज्ञाः। आदौ अस्माकं सभापतयः सन्ति आचार्य हरेकृष्ण सत्पति महोदयाः, सर्वशास्त्र विशारदाः, शास्त्रकल्पप्रत्यतुल्याः। तेषां चरणनयनयोः एव मम भक्तिनलिनीम् अर्पयामि। अपरं च तेनैव धन्यवादवचनं तेषां चरणकमले समर्पयामि। आचार्यः किशोरचन्द्र पाढिवर्याः अस्माकं तु प्रकृष्ट मार्गदर्शकाः व्याकरणपरिवारस्य। अतः आचार्याणां किशोरचन्द्र पाढिवर्याणाम् उपस्थितिः सदा सर्वदा अस्माकं प्रेरणा दायिनी भवति। आचार्याणाम् उपस्थित्या वयं कृतकृत्याः धन्यधन्याः। तेषां चरणकमलयोः पुनः पुनः प्रणामम् वितरामि। आचार्याः राकेशदास महोदयाः युवानः विद्वांसः अस्माकमपि मित्रमणयः कदाचित् ते कनिष्ठभ्रातृकल्पाः भवन्ति। शास्त्रैकदक्षाः अप्रतिहतगतयः काव्यमार्गे, व्याकरणमार्गे, दर्शनमार्गे समीचीने स्थाने स्थित्वा भारतस्य सर्वत्र संस्कृतसाहित्यस्य प्रचारं कुर्वन्ति। एतदर्थं ते धन्यधन्याः भवन्ति। व्यासश्री परिवारोऽपि अद्य धन्यः सञ्जातः एतादृशां विदुषां वैचर्या। अतः तेषां कृते अपि धन्यवादवाक्यं व्याहरामि।
ये सदा सर्वदा अस्माभिः संयुक्ताः सन्तः कार्यक्रमे स्वागतिकरूपेण उपस्थिताः भवन्ति आचार्याः प्रशान्तकुमार महलावर्याः। ये प्रशान्तकुमार महलावर्याः अपि धन्यवादार्हाः। दुर्गाशरणरथ महोदयाः इति नान्दीवाक्येन अस्माकं कार्यक्रमं परिचालयन्ति। तेभ्यः अपि धन्यवादवाक्यं व्याहरामि। अन्ये काश्मीरात् प्रारभ्य कन्याकुमारीं यावत् अतः मुम्बईतः प्रारभ्य आसामं यावत् ये विद्वांसः अत्र समुपस्थिताः सन्ति। बहवः विद्वांसः अद्य तु मन्ये 70 अधिकाः विद्वांसः एव संयुक्ताः सन्ति। अस्माकं तु लक्ष्यमासीत् यत् तत्र शोधछात्राः एव आगच्छन्तु, किन्तु इदानीं वयं पश्यामः सर्वे विद्वांसः एव अत्र आगच्छन्ति। अतः अस्माकमेव तथा सत्पति महोदयैः उक्तं यत् अस्माकं यः प्रयासः स प्रयासः एव विजयी भवति। अस्तु, शास्त्राणां चर्चा भवति, शास्त्राणां संवर्धनं भवति। एतेषां सर्वेषां व्याख्यानानां प्रकाशननिमित्तं प्रचेष्टा क्रियते, अपि च यूट्यूब् माध्यमेन प्रदर्शनार्थं प्रचेष्टा क्रियते। अतः मन्यः भवन्तः सर्वे संयुक्ताः भवन्तु। व्यासश्रीपरिभाषा यत् लक्ष्यमस्ति शतमेधयज्ञः तस्य समापने अस्मान् साहाय्यं कुर्वन्तु। सर्वेभ्यः धन्यवादवाक्यं पुनः समर्प्य आगामिनि भानुवासरे यत् अस्माकं तु व्याकरण शृङ्खलायाः अंतिम पर्व वर्तते, तत्र सर्वे संयुक्ताः भवन्तु। आचार्याणां गोपवन्धुमिश्र महोदयानां मुखारविन्दात् वयं श्रुष्यामः प्रत्ययपाश्चात्य संस्कृत व्याकरण परंपरा। अस्तु, इदा पुनः प्रारम्भं करिष्यामः यत् वस्तुतः संस्कृत साहित्यस्य जीवातुभूतं भवति काव्यशास्त्रमुररित्युक्ते 20 व्याख्यानानि भविष्यन्ति। अस्तु, इदानीं शान्तिपाठस्य कालः समागतः। उमाकान्त पण्डा महोदय अनुरुध्यन्ते। अस्माकं निर्देशकः शान्तिमन्त्रम् उपस्थापयन्तु। श्री गुरुभ्यो नमः। हरिः ओम्। ओम देहो शांतिः, अंतरिक्षं शांतिः, पृथिवी शांतिः, रापः शांतिः, ओषधय शांतिः, वनस्पतय शांतिः, विश्वे देवा शांतिः, ब्रह्मा शांतिः, सर्वं शांतिः, शांतिरेव शांति, सामा शांतिरेधि। ओम शांतिः शांतिः शांतिः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांतिः शांतिः शांतिः। ओम सर्वेभ्यो। अस्माकं धनञ्जय भंज महोदयाः सुरतः सन्ति। ते तु सर्पं वृत्तान्तं नीत्वा संवादपत्रे प्रकाशयन्ति। तेभ्यः धन्यवादवाक्यम्। अस्माकं छात्र एव भवति विश्वनाथ महतो, स तु सदा सर्वदा प्रयासं कृत्वा अस्माकं कार्यक्रमं यूट्यूब् मध्ये प्रचारयति। अतः तस्य कृते अपि धन्यवादवाक्यम् आशीर्वादवाक्यं च सर्वेषां विदुषां प्रयच्छामः, येन तेषां भविष्यत् उत्तरोत्तरम् उन्नतिमयम् अस्ति। अस्तु, इदानीं वयं सर्वे मिलित्वा एव विश्वकल्याणार्थं प्रार्थनां करिष्यामः। सर्वे अनुरोधं कुर्वन्तु। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु, सर्वे सर्वे पश्यन्तु। ओम शांति। संस्कृतम बोल संस्कृत माता की जय। सर्वेभ्यः नमो नमः। आगामिवासरे तत्र तु व्याकरणशास्त्रस्य ये ग्रन्थाः सन्ति तेषां ग्रन्थानां परिचयात्मकः एव परिचयात्मकव्याख्यानं भविष्यति। तत्र प्राच्यव्याकरणग्रन्थानां पाश्चात्यव्याकरणग्रन्थानां च आचार्याः सत्पति महोदयाः सन्ति, महोदयाः सन्ति। तेषां सर्वेषामेव आशीर्वादं स्वीकृत्य कार्यक्रमः अत्रैव उपसंहरामि। धन्यवादः, प्रणाम। सर्वेभ्यः नमो नमः। नमो नमः महोदय।